वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। प्रणम्य शिरसा देव पितामहमहेश्वर नाट्यशास्त्रं प्रवक्ष्यामि ब्रह्मणा यदुदाहृतम्। सर्वेभ्यो नमो नमः। मम नाम निरुपमा वारिक। अहं केन्द्रीय संस्कृत विश्वविद्यालयस्य श्रीरणवीरपरिसरस्य विद्याशाखा शिक्षाशास्त्री प्रथमवर्षस्य छात्रा अस्मि। मम अनुक्रमाङ्क 7। अहम् अधुना पञ्चमपत्रं शैक्षिकप्रबन्धन विषये चतुर्थ अनुवृत्ति मध्ये भौतिकसंसाधनानि अन्तर्गते विद्यालयस्य उपकरणानि अर्थात् इत्यस्य आङ्ग्लभाषा अर्थः भवति फर्निचर् इत्यस्मिन् विषये अहं सम्यक्तया वदामि। प्रथमतः यदि विद्यालयस्य छात्राणां स्वास्थ्यस्य शरीर नैतिकविकास मानसिकेन सह घनिष्ठसम्बन्धः वर्तते। विद्यालयस्य उपकरणानां प्रकार आकारस्य अनुपयुक्त भवेत्। भौतिकसंसाधनानि शैक्षिकप्रबन्धने परिवर्तनं कृत्वा महत्त्वपूर्णं द्वयं पङ्क्तिः अस्ति। प्रथमपङ्क्तिः शिक्षकाणां कार्यकर्तॄणां कार्योपकरणस्य कुशलतया विकासः एवं अपरं भवति कार्यसम्पादनस्य परिस्थिति प्रकाशः परिष्कारः एवं रूपेण भवति। यदि तर्हि छात्राणां पाचनतन्त्रे विकारः नेत्रयोः विकारः अनुचितः उपयुक्तः जायते। परन्तु शैक्षिकप्रबन्धने भौतिकसंसाधनानि मध्ये एवं प्रकारेण साधारणतः छात्राणाम् उद्देश्यप्राप्तेः सन्दर्भे विद्यालयस्य उपकरणानि येन प्रकारेण एतानि भिन्नभिन्नप्रकारेण भवन्ति। तत् यथा उत्पीठिका पिपीलिका मार्जनी सुधाखण्ड क्रीडासामग्रीणाम् एवं प्रकारेण च भवति। नमो नमः।